नवमे पाठे सकारसन्धिं पठामः। सकारादेशः भवति, विसर्गस्य स्थाने सकारः आदेशः भवति, सकारः इति परिवर्तनं भवति, अतः एतस्य नाम सकारादेशसन्धिः। अत्र स्थितिः एवं भवति, विसर्गः भवति, विसर्गस्य अनन्तरं च छ त थ ट ठ श अथवा स इत्येतेषु वर्णेषु यदि कोऽपि वर्णः अस्ति, एते वर्णाः ये सन्ति सामान्यतया कर्कषव्यञ्जनम् अस्ति। नाम प्रथम द्वितीय अक्षरम् अस्ति स श श इत्येते वर्णाः सन्ति। वस्तुतः अत्र कर्कषव्यञ्जनं यदस्ति तत्र कर्कषव्यञ्जनेषु क ख प फ इत्येते चत्वारः वर्णाः न सन्ति, अन्ये वर्णाः अत्र सन्ति। तर्हि एवं पुनः अवगच्छामः। विसर्गः, विसर्गस्य अनन्तरं यदि च छ त थ ट ठ स श श इत्येतेषु वर्णेषु यदि कश्चित् वर्णः अस्ति तर्हि विसर्गस्य स्थाने सकारः भवति। एष एव सकारादेशसन्धिः। उदाहरणे वयम् अवगच्छामः। अत्र इदानीं शिष्यः इति अस्ति, अत्र विसर्गः अस्ति, तदनन्तरम् अत्र ते अस्ति, शिष्यः ते। अत्र विसर्गस्य अनन्तरम् अत्र तकारः अस्ति, अतः अत्र विसर्गस्य स्थाने सकारः अस्ति। अत्र एषः अंशः अवधातव्यः अस्ति। अत्र स्वरवर्णः कोऽपि नास्ति, पूर्वमपि स्वरवर्णः न द्रष्टव्यः, अनन्तरमपि स्वरवर्णः न द्रष्टव्यः। विसर्गस्य स्थाने यदि इत्येतेषु वर्णेषु कश्चन वर्णः अस्ति तर्हि सकारादेशः भवति। शिष्यास्ते, अत्र विसर्गस्य स्थाने सकारः जातः। शुभ्रः चन्द्रः, अत्र विसर्गः अस्ति, विसर्गस्य अनन्तरं चकारः अस्ति, अतः अत्र विसर्गस्य स्थाने सकारः भवति। अत्र श्चुत्वसन्धेः प्रसङ्गः अपि आयाति। यदि वयं पूर्वं पठितवन्तः, यदि सकारस्य षकार अथवा च वर्गानां योगः भवति तर्हि श्चुत्वं भवति, सकारस्य स्थाने षकारः अथवा च वर्गः भवति। अतः एतस्य सकारस्य स्थाने एषः सकारः भवति, श्चुत्वसन्धिः भवति। अतः अत्र एवं शुभ्रः तस्य स्थाने षकारः जातः, शुभ्रश्चन्द्रः। यथा श्चुत्वप्रसङ्गः अत्र आयाति तथा अत्र ष्टुत्वप्रसङ्गः अपि आयाति। यदि सकारस्य अनन्तरं षकारः अथवा टवर्गः आयाति तर्हि ष्टुत्वं भवति। यथा शिवः षण्मुखः, अत्र विसर्गः अस्ति, विसर्गस्य अनन्तरम् अत्र षकारः अत्र अस्ति इति कारणेन विसर्गस्य स्थाने सकारादेशः भवति। सकारेण सह षकारस्य योगः अस्ति इति कारणेन अत्र एतस्य सकारस्य स्थाने एषः सकारः जातः, शिवषण्मुखः इति रूपं भवति। एवं तर्हि सकारादेशसन्दर्भे श्चुत्वसन्धिः ष्टुत्वसन्धिः इति सन्धिद्वयमपि प्रवर्तते। इदानीं वयं पुस्तकस्थ उदाहरणानि पठामः, एतं सन्धिं च अवगच्छामः। शिष्यः ते, शिष्यस्ते। अत्र वयं बोधनक्रमे एतम् उदाहरणं परिशीलितवन्तः स्मः। ततः सर्वे, अत्र विसर्गस्य अनन्तरं सकारः अस्ति इति कारणेन विसर्गस्य स्थाने सकारः जातः अस्ति, ततः सर्वे। तस्याः स्यूततः, अत्र विसर्गस्य अनन्तरं सकारः अस्ति इति कारणेन विसर्गस्य स्थाने सकारः जातः अस्ति, अतः तस्याः स्यूततः। इदानीं षकारार्थम् उदाहरणमस्ति शुभ्रः चन्द्रः, शुभ्रश्चन्द्रः। अत्र विसर्गस्य अनन्तरं
चकारः अस्ति इति कारणेन विसर्गस्य स्थाने सकारः इति जातः अस्ति। कृष्णः च, कृष्णश्च। कृष्णः विसर्गस्य अनन्तरम् अत्रापि चकारः अस्ति इति कारणेन विसर्गस्य स्थाने सकारः जातः। अपि च अत्र श्चुत्वसन्धेः प्रसङ्गः अपि अस्ति। सकारस्य स्थाने शकारः अपि भवति। कृष्णश्च। मातुः चरणौ, अत्रापि विसर्गस्य अनन्तरं सकारः भवति। सकारस्य चकारेण सह योगः अस्ति इति कारणेन शकारः अपि प्रवर्तते। अतः मातुश्चरणौ। तथैव सेवकः छत्रम्, अत्र विसर्गस्य अनन्तरं छकारः अस्ति। अत्रापि विसर्गस्य स्थाने सकारः तु भवत्येव, सकारस्य छकारेण सह योगः अस्ति इति कारणेन शकारः इति श्चुत्वसन्धेः नियमः अपि प्रवर्तते। उच्चैः चर्चाम्, उच्चैश्चर्चाम्। उच्चैः विसर्गस्य अनन्तरं चकारः अस्ति, अतः विसर्गस्य स्थाने सकारः भवति। पुनः चकारेण सह योगः अस्ति इति कारणेन पुनः शकारः अपि भवति। उच्चैश्चर्चाम्। एवमेव शकारार्थम् उदाहरणानि अत्र दत्तानि सन्ति। शिवः षण्मुखम्। शिवः इति विसर्गः अस्ति, विसर्गस्य अनन्तरं शकारः अस्ति इति कारणेन विसर्गस्य स्थाने सकारः भवति। सकारस्य शकारेण सह योगः अस्ति इति कारणेन अत्र शकारः इति ष्टुत्वसन्धिः प्रवर्तते। अतः शिवषण्मुखम् इति भवति। यः टीकते, अत्र विसर्गस्य अनन्तरं टकारः अस्ति, अतः विसर्गस्य स्थाने सकारः भवति। सकारस्य टकारेण सह योगः अस्ति इति कारणेन शकारः इति ष्टुत्वसन्धेः नियमः प्रवर्तते। अतः यष्टीकते। सकार संधि संदर्भे यं नियमं वयम् अवगतवन्तः, अत्र तस्य एव वाक्येषु कथं प्रयोगः भवति अत्र पुस्तके उदाहरणानि दत्तानि सन्ति। तानि अहं पठामि, वयं शृणुमः। अपि च एतादृश सन्धिप्रसङ्गे वयं सन्धिविच्छेदं कृत्वा पठामः। तथा न वाक्यपठनसन्दर्भे अथवा कथा इत्यादिषु यदा एतादृशसन्धिः आगच्छति तदा वयं सन्धियुक्तं पदमेव कथं पठामः इति ध्यानेन शृण्वन्तु। यथा अत्र प्रथमम् उदाहरणम् अस्ति। शुभ्रश्चन्द्रः आकाशे विराजते। शिष्यस्ते अहम् इति अर्जुनः कृष्णम् अवदत्। रामः कृष्णश्च गृहं गतवन्तौ। ततः सर्वे कार्यम् आरब्धवन्तः। अहं मातुश्चरणौ प्रणमामि। सेवकश्छत्रं गृहीत्वा आगतः। शिवषण्मुखम् अवदत्। यष्टीकते सः टीकाकारः इति उच्यते। भगिन्यास्यूततः धनं पतितं। ते उच्चैश्चर्चाम् अकुर्वन्। अत्र इतोपि उदाहरणानि दत्तानि सन्ति, वयं तं पठामः। तुष्टः स्थितप्रज्ञः। तुष्टस्थितप्रज्ञः। अत्र विसर्गः अस्ति, विसर्गस्य अनन्तरं सकारः अस्ति, अतः विसर्गस्य स्थाने सकारः भवति। सिद्ध्यसिद्ध्योः समः। सिद्ध्यसिद्ध्योः समः। अत्रापि विसर्गस्य अनन्तरं सकारः अस्ति इति कारणेन विसर्गस्य स्थाने सकारः जातः। अधिकारः ते अधिकारस्ते। विसर्गस्य अनन्तरं तकारः अस्ति इत्यतः अत्र विसर्गस्य स्थाने सकारः जातः। कः चित् कश्चित्। अत्र विसर्गस्य अनन्तरं चकारः अस्ति, अतः विसर्गस्य स्थाने आरम्भे सकारः भवति। पुनः सकारेण सह चवर्गस्य योगः इत्यतः तत्र श्चुत्वसन्धेः कारन्तः
शकारः अपि भवति। इन्द्रियार्थेभ्यः तस्य, इन्द्रियार्थेभ्यः अत्र विसर्गस्य अनन्तरं तकारः अस्ति, अतः विसर्गस्य स्थाने सकारः जातः अस्ति। सङ्गः तेषु, अत्रापि विसर्गस्य स्थाने सकारः जातः, यतः अग्रे तकारः अस्ति। इन्द्रियैः चरन्, इन्द्रियैश्चरन्, अत्र विसर्गस्य अनन्तरं चकारः अस्ति इत्यतः विसर्गस्य सकारादेशः भवति। सकारेण सह चकारस्य योगः इत्यतः शकारः इति श्चुत्वसन्धिः भवति। इन्द्रियैश्चरन्। अभावयतः शान्तिः, अत्र विसर्गस्य अनन्तरं शकारः अस्ति इत्यतः विसर्गस्य स्थाने सकारः भवति। पुनः सकारस्य शकारेण सह योगः अस्ति इत्यतः सकारस्य शकारः इति श्चुत्वसन्धिः प्रवर्तते। भावयन्तः श्रेयः, भावयन्तः विसर्गस्य अनन्तरं शकारः अस्ति। पुनश्च पूर्ववत् सकारस्य शकारेण सह योगः इत्यतः शकारः इति श्चुत्वसन्धिः प्रवर्तते। सन्तुष्टः तस्य, सन्तुष्टस्तस्य, अत्र विसर्गस्य अनन्तरं तकारः इत्यतः विसर्गस्य स्थाने सकारः जातः। असक्तः सततम्, अत्र विसर्गस्य अनन्तरं सकारः अस्ति इति कारणेन विसर्गस्य स्थाने सकारः जातः अस्ति। अत्र अभ्यासेषु उदाहरणानि दत्तानि सन्ति, तत्र अस्माभिः सन्धिविच्छेदः करणीयः अस्ति। प्रथमम् उदाहरणमस्ति बालाश्चतुराः, बालाः चतुराः इति वयम् एवं सन्धिविच्छेदं कुर्मः। पुनश्च वयं नियमान् अपि मनसि स्थापयामः। तदनन्तरम् उत्तरमालायां यानि उत्तराणि दत्तानि सन्ति ततः स्वकीयम् उत्तरं मेलयित्वा आत्मनः परिशीलनमपि कुर्मः। अत्र सन्धिविच्छेदः दत्तः अस्ति, अस्माभिः सन्धिः करणीयः अस्ति। सर्वैः छात्रैः, अत्र विसर्गस्य अनन्तरं छकारः अस्ति इति कारणेन विसर्गस्य स्थाने सकारः करणीयः। तदनन्तरं सकारस्य छकारेण सह योगः अस्ति इति कारणेन श्चुत्वसन्धिः भवति, नाम शकारः प्रवर्तते, अतः सर्वैश्छात्रैः इति भवति। एवमेव इतरेषु उदाहरणेषु अस्माभिः विचिन्त्य अभ्यासः करणीयः। पुनः वयम् उत्तरमालातः स्वकीय उत्तरं मेलयित्वा आत्मनः परिशीलनमपि कर्तुं शक्नुमः।